सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। त्रयप्रश्नाः। चन्द्रवर्मा काशीराज्यस्य राजा। कदाचित् तस्य मनसि त्रयप्रश्नाः उत्पन्नाः। उत्तमं कार्यं किम्? उत्तमपुरुषः कः? उत्तमा वेला च का इति। स उत्तरं प्राप्तुं बहुधा प्रयत्नं कृतवान्, किन्तु तृप्तिकरम् उत्तरं कुतश्चित् अपि न प्राप्तं तेन। एकस्मिन् दिने स मृगयार्थम् अरण्यं गतवान्। मृगयया नितरां श्रान्तः सः विश्रामार्थं स्थलम् इच्छन् परितः दृष्टिं प्रसारितवान्। अनतिदूरे एव कश्चन आश्रमः तेन दृष्टः। सः तम् आश्रमं प्राविशत्। तदवसरे तत्रत्यः सन्यासी जलसेचनं कुर्वन् आसीत्। राज्ञः आगमनं ज्ञात्वा स सन्यासी तं स्वागतीकृत्य फलादिदानेन सत्कृतवान्। तस्य आतिथ्येन राजा सन्तुष्टः अभवत्। अचिरात् एव कश्चन व्रणितः ग्रामीणः तत्र आगतः। सन्यासी झटिति एवं व्रणं स्वच्छीकृत्य पट्टिकया बद्ध्वा यथोचितम् औषधोपचारं कृतवान्। मधुरवचनैः व्रणितस्य सान्त्वनम् अपि कृतवान्। आश्रमात् प्रस्थातुम् उद्युक्तः राजा आत्मानं बाधमानान् प्रश्नान् सन्यासिनं निवेद्य यथोचितम् उत्तरम् अयाचत्। तदा सन्यासी अवदत्, एतेषां प्रश्नानाम् उत्तरम् एतावता व्यवहारेण एव अहं सूचितवान् अस्मि। भवतः आगमनकाले अहं सस्यापोषणे निरतः आसम्। विरामकाले सर्वदा अपि अहं किमपि कार्यं करोमि एव। विनालस्यं क्रियमाणं सत्कर्म एव उत्तमं कार्यम्। यः अन्येषां साहाय्यार्थम् उद्युक्तः भवेत् स एव उत्तमपुरुषः। कष्टग्रस्तानां सेवायै यः समयव्ययीक्रियेत् सा एव उत्तमा वेला इति। सन्यासिनः एतदुत्तरं श्रुत्वा सन्तुष्टः राजा सन्यासिनं नमस्कृत्य राजधानीं गतवान्।